ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै नमः। ओं नमः शिवाय। ओं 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 श्रीगुरुभ्यो नमः। मुगिलचल्ल वेणुगोपाल दत्तात्रेय नमः। ओं श्री मातंगी देव्यै नमः। श्री मातंगी कवचं सुमुखी कवचं। श्रीपार्वत्युवाच देवदेव महादेव सृष्टिसंहारकारक मातङ्ग्या कवचं ब्रूहि यदि स्नेहोऽस्ति ते मयि। शिव उवाच अत्यन्तगोपनं गुह्यं कवचं सर्वकामदं तव प्रीत्या मया ख्यातं नान्येषु कथ्यते शुभे। सपदं कुरु मे देवी यदि किंचित् प्रकाशसे अनया सदृशी विद्या न भूता न भविष्यति। ध्यानं शवासनां रक्तवस्त्रां युवतीं सर्वसिद्धिदां एवं ध्यात्वा महादेवीं पठेत् कवचमुत्तमं। कवचम् उच्चिष्टं रक्षन् रक्षतु शिरः शिखां चण्डालिनी ततः। उच्चिष्टं रक्षतु शिरः शिखां चण्डालिनी ततः। सुमुखी कवचं रक्षेद्देवी रक्षतु चक्षुषी महापिशाचिनी पायान्नासिकां ह्रीं सदावतु। तः पातु कण्ठदेशं मेटः मेटः पातु हृदयं तथा। थो भुजौ बाहुमूले च सदा रक्षतु चिण्डिका। ऐं च रक्षतु पादौ मे सौः कुक्षिं सर्वतः शिवा। ऐं ह्रीं कटिदेशं च ॐ ह्रीं सन्धिषु सर्वदा। ज्येष्ठमातङ्ग्यं गुलीर्मे अङ्गुल्यग्रे नमामि च। उच्चिष्टचाण्डाली मां पातु त्रैलोक्यस्य वशङ्करी। स्वे स्वाहा शरीरं मे सर्वसौभाग्यदायिनी। उच्चिष्टचाण्डाली मातङ्गी सर्ववशङ्करी नमः। स्वाहा स्तनद्वयं पातु सर्वशत्रुविनाशिनी। अत्यन्तगोपनं देवी देवैरपि सुदुर्लभम् भ्रष्टेभ्यः साधकेभ्योऽपि द्रष्टव्यं न कदाचन। दत्तेन सिद्धिहानिः हानिः स्यात् सर्वदा न प्रकाश्यताम्। उच्छिष्टेन बलिं दत्त्वा शनौ वा मङ्गले निशि रजस्वलाभगं पृष्ट्वा जपेन्मन्त्रं च साधकाः रजस्वलाया वस्त्रेण होमं कुर्यात् सदा सुधीः। यज्ञविद्यायितो नास्ति नियमो नास्ति कश्चन। अष्टसहस्रं जपेन्मन्त्रं दशांशं हवनाधिकं भोज्यपत्रे लिखित्वा च रक्तसूत्रेण वेष्टयेत्। प्राणप्रतिष्ठामन्त्रेण जीवन्यासं समाचरेत्। स्वर्णमध्ये तु संस्थाप्य धारयेत् दक्षिणे करे। सर्वसिद्धिर्भवेत् तस्य अचिरात् पुत्रवान् भवेत्। रेभिर्वामकरे धार्यं बहुपुत्रा भवेत् तथा। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च साङ्गना। जीवद्वत्सा भवेत् स्वापे। समृद्धिर्भवति ध्रुवं शक्तिपूजां सदा कुर्यात्। शिवाबलिं प्रदापयेत्। इदं कवचमज्ञात्वा मतङ्गेयो जपेत् सदा तस्य सिद्धिर्भवति पुरश्चरणलक्षतः। इति श्रीरुद्रयामलतन्त्रे मातङ्गी सुमुखी कवचं सम्पूर्णम्। ॐ मातङ्गी देव्यै नमः। ॐ श्रीमातङ्गी देव्यै नमः।
नमः। ॐ श्रीमातङ्गे देव्यै नमः। ॐ श्रीमातङ्गे देव्यै नमः। ॐ श्रीमातङ्गे देव्यै नमः। ॐ श्रीमातङ्गे देव्यै नमः। ॐ मातङ्गी स्तोत्र श्री मातङ्गी स्तोत्रम्। ॐ ईश्वरोवाच आराध्यमातश्चरणाम्बुजे ते ब्रह्मादयो विश्रुतकीर्तिमापुः अन्ये परं वा विभवं मुनीन्द्राः परां श्रियं भक्तिपरेण चान्ये नमामि देवीं नवचन्द्रमौळे मातङ्गिनीं चन्द्रकलावतंसाम् आम्नाय प्राप्तिप्रतिपादितार्थं प्रबोधयन्तीं प्रियमादरेण विनम्रदेवासुरमौलिरत्नैर्नीराजितं ते चरणारविन्दं भजन्ति ये देवि महीपतीनां व्रजन्ति ते सम्पदमादरेण कृतार्थयन्तीं पदवीं पदाभ्याम् आस्पालयन्ती कृतवल्लकीं तां मातङ्गिनीं सद्हृदयां दधिनोमि लीलं सुखं सुदनितं बिम्बां कालीदलेनार्पितकर्णभूषां मादीमदोद्भूर्णितनेत्रपद्मां घनस्थलीं शम्भुवधूं नमामि कटिल्लताकान्तिमनर्घ्यभूषां चिरेण लक्ष्यं नवलोमराज्य मरामि भद्या जगतामधीशे वलित्रयाढ्यं तममध्यमम्बा नीलोत्पलं सुश्रियमावहन्त्य कान्त्या कटाक्षैः कमलाकराणां कदम्बमालङ्कितकेशपाशं मातङ्गकन्यां हृदि भावयामि ध्यायेयमारक्तकपोलबिम्बम् बिम्बाधरन्यस्तललामर्वस्य लीलालकमायताक्षं मन्दस्मितं ते वदनं महेशि स्तुत्यानया शङ्करधर्मपत्नीं मातङ्गिनीं वागसि देवतां तां सुवन्ति ये भक्तियुता मनुष्या परां श्रियं नित्यमुपाश्रयन्ते परत्र कैलासतते कैलासतले वसन्ते उज्जद्भानुमरीचिवीचिविलसद्वासोऽवसानां परां गौरीं सङ्गतिपानकत्परकरामानन्दकन्धोद्भवां गुञ्जागार चलद्विहार हृदयामापीन तुङ्गस्तनहासनीं मत्तस्मेरमुखीं नमामि सुमुखीं शावासनासेदुषीम्। इति रुद्रयामले मातङ्गी स्तोत्रं सम्पूर्णम्। ॐ मातङ्गी देव्यै नमः। ॐ मातङ्गी देव्यै नमः। ॐ श्रीमातङ्गी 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 देव्यै नमः। श्रीमातङ्गी हृदयम्। ॐ एकदा कौतुकाविष्टा भैरवं भूतसेवितं भैरवी परिप्रच्छ सर्वभूतहिते रता
श्रीभैरव्युवाच भगवन् सर्वधर्मज्ञ भूतवात्सल्यभावना अहं तु वेत्तुमिच्छामि सर्वभूतोपकारम् केन मन्त्रेण जप्तेन स्तोत्रेण पठितेन च सर्वदा श्रेयसां प्राप्तिर्भूतानां भूतिमिच्छतां श्रीभैरव उवाच शृणु देवी तव स्नेहात् प्रायो गोप्यमपि प्रिये कथयिष्यामि तत्सर्वं सुखसम्पत्करं शुभं पठतां शृण्वतां नित्यं सर्वसम्पत्तिदायकं विद्यैश्वर्यसुखावाप्ति मङ्गलप्रदमुत्तमं मातङ्ग्या हृदयं स्तोत्रं दुःखदारिद्र्यभञ्जनं मङ्गलं मङ्गलानां च यस्ति सर्वसुखप्रदम् अस्य श्रीमातङ्गी हृदयस्तोत्रमन्त्रस्य दक्षिणामूर्तिऋषिः विराट्चन्दः मातङ्गी देवता ह्रीं बीजम् ॐ शक्तिः क्लीं कीलकं सर्ववाञ्छितार्थसिद्ध्यर्थे पाठे विनियोगः ऋष्यादिन्यासः ॐ दक्षिणामूर्तिऋषये नमः शिरसि विराट्छन्दसे नमो मुखे मातङ्गी देवतायै नमः हृदि ह्रीं बीजाय नमः गृहे ॐ शक्तये नमः पादयोः क्लीं कीलकाय नमो नाभौ विनियोगय नमः विनियोगय नमः सर्वाङ्गे करन्यास ओं ह्रीं अंगुष्ठाभ्यां नमः ओं क्लीं तर्जनीभ्यां नमः ओं हूं मध्यमाभ्यां नमः ओं ह्रीं अनामिकाभ्यां नमः ओं क्लीं कनिष्ठिकाभ्यां नमः ओं हूं करतलकरपृष्ठाभ्यां नमः अंगन्यासः ओं ह्रीं हृदयाय नमः ओं क्लीं शिरसे स्वाहा ओं हूं शिखायै वौषट् ओं ह्रीं नेत्रत्रयाय वौषट् ओं क्लीं कवचाय हुं ओं हूं हस्तप्रास्त्राय फट् ध्यानं श्यामां शुभ्रां सुबालां तिकमलनयनां रत्नसिंहासनस्थां भक्ताभीष्टप्रदात्रीं सुरनिकरकरासेव्यकञ्जाङ्घ्रियुग्मां नीलाम्बोजां सुकान्तिं निशिचरनिकरारण्यधावाग्निरूपां मावहन्तीमभिमत फलदां मोदिनीं चिन्तयामि नमस्ते मातङ्ग्यै मृदुमुदिततन्वै तनुमतां परश्रेयोदायै कमलचरणध्यानमनसां सदा संसेव्यायै सदसि विबुधै दिव्यधिषणै दयार्द्रायै देव्यै दूरित दलनोद्दण्डमनसे परं मातस्तेयो जपति मनुमव्यग्रहृदयः कवित्वं कल्पानां कलयति सुकल्पः प्रतिपदम् अपि प्रायो रम्यामृतमयपदा तस्य ललिता नटीं मन्या वाणी नटति रसनायाञ्च बलिता तव ध्यायन्तो ये वपुरनुजपन्ति प्रवलितं सदा मन्त्रं मातर्नहि भवति तेषां परिभवः कदम्बानां मालाः शिरसि युञ्जन्ति सदये भवन्ति प्रायस्ते युवति जनयूथस्तव शगा स्ववशगाः सरोजै साहस्रै सरसिजपदद्वन्द्वमपि ये सहस्रं नामोक्त्वा तदपि तव जेन्तं मनुमितं पृथज्ञाम्ना तेनायुतकलितमर्पन्ति खलु ते सदा देवत्राणप्रणमितपदम्बोजयुगलाः तव प्रीत्यै मातर्ददति बलिमाधाय बलिना समत्सं मांसं मां समत्सं मांसं वा सुरुचिरसितं राजरुचितं
सुपुण्यायी स्वान्तस्तव चरणमोदैकरसिका ओ भाग्यं तेषां त्रिभुवनमलं वश्यमखिलं लसल्लोलस्रोता श्रोत्राभरण किरणक्रान्तिकलितं मितस्मित्यापन्न प्रतिभितममन्नं विकरितं मितस्मेरज्योत्स्नाबलितपलित प्रतिफलित भाभिर्विगरितं मुकाम्बोजं मातस्तव फलिफरिलुठद्भ्रूमधुकरं रमाये ध्यायन्ति त्यजति न हि तेषां सुभवनं परः श्रीमातङ्ग्या जपति हृदयाख्यसुमनसा मयं सेव्यः सद्योऽभिमत फलदश्चातिलति पश्चाति ललितः नरा ये शृण्वन्ति स्तवमपि पठन्ति मम निशं न तेषां दुष्प्राप्यं जगति यदलभ्यं यदविशदां धनार्दी धनमाप्नोति दारार्दी सुन्दरीं प्रियां सुतार्दी लभते पुत्रं स्तवस्यास्य प्रकीर्तनात् विद्यार्थी लभते विद्यां विविधां विभवप्रदां जयार्दी पठनादस्य जयं प्राप्नोति निश्चितं नष्टराज्यो लभेद्राज्यं सर्वसम्पत्समाश्रितं कुबेरसमसम्पत्तिः स भवेद्हृदयं पठन् किमत्र बहुनोक्तेन यद्यदिच्छति मानवः मातङ्गी हृदयस्तोत्र पाठात् सर्वमाप्नुयात् इति श्रीदक्षिणामूर्तिसंहितायां मातङ्गी हृदयस्तोत्रं सम्पूर्णं। लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओम शांति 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 स्वस्ति।